ओम कर्णोऽग्निवर्णस्य विद्वानं देवसेव वसिष्ठाय यजिष्ठवन्यपुरुषाः विश्वे देशाः स्वाहा। यदा स्वाहा स्वाहा ओम अक्षस्थले कुसा कुसा शुभ शुभ एकासमित अज्ज नारिकेल वस्त्र पटसूत्र सुवर्ण गंध पुष्पमासत्य अज्जस्थाने मज्ज निवाप अज्जाभिषेक प्रचग्निकरण शुभ सूच प्रजापन प्रथम कुसूत्रेण शुभ सूच समार्जन मूले मूल मध्य मध्य पुनः अग्रे अग्र अग्रंत मूल पर्यन्त पुनः प्रतिपद अधमुखताय भौमनिद्रान अज्जदेवासन अज्जदेवासनम् अपरकुशतेन अज्जद्रवणम् अज्जभक्षण भूर्भुवस्व भौतिकानामाग्ने शिष्टानगच्छ गुरुणमाग्ने प्रायच्छ ओम अग्निनिन्द्राखिलमिन्द्रस्य कौचिकरूपाक्षरसि विष्णुरूपाय श्री गुरुणमाग्नेर्देवता पूजाकर्मणे विनियोगः ओम अग्ने नमः सर्वदेवपुष्टाय अस्त्राय ध्यानं ओम सुदिविदं काञ्चनाः भवदपमकोपसितं वन्दितं सर्वपक्षे।